पक्षे एकादश्यां महानिशि साक्षात् भगवता प्रोक्तम् तदक्षरश उच्यते। ब्रह्म सम्बन्धकरणात् सर्वेषां देहजीवयो सर्वदोषनिवृत्तिः दोषा पञ्चविधा स्मृता सहजादेशकालोक्ता लोकवेद निरूपिता संयोगजा स्पर्शजाश्च न मन्तव्या कथञ्चन अन्यथा सर्वदोषाणां न निवृत्तिः कथञ्चन असमर्पितवस्तूनां तस्मात् वर्जनमाचरेत् निवेदिभिः समर्प्यैव सर्वं कुर्यादिति स्थितिः न मतं देवदेवस्य सामीभुक्तसमर्पणम् तस्मादादौ सर्वकार्ये सर्ववस्तु समर्पणम् दत्तापहारवचनम् तथा च सकलं हरे न ग्राह्यमिति वाक्यं हि भिन्नमार्गपरं मतम् सेवकानां यथा लोके व्यवहारः प्रसिद्ध्यति तथा कार्यं समर्प्यैव सर्वेषां ब्रह्मता तत गंगात्वं सर्वदोषाणां गुणदोषादिवर्णना गंगात्वेन निरूप्या स्यात् तत्त्वतत्रापि चैव हि। श्रीमद्वल्लभाचार्य विरचितं सिद्धान्तरहस्यं सम्पूर्णम्। चिंता कापि न कार्यात् निवेदितात्मभिः कदापीति भगवानपि पूर्तिस्थो न करिष्यति लौकिकीं च गतिम् निवेदनं तु स्मर्तव्यम् सर्वथा तादृशैः जनैः सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपृचेत् अज्ञानादथवा ज्ञानात् कृतमात्मनिवेदनम् यैः कृष्णशास्त्रतः प्राणैः तेषां का परिदेवना तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः लोके साध्यं तथा वेदे हरिस्तु न करिष्यति पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवता किल सेवाकृतिर्गुरोराज्ञा बाधनं वा हरिच्छया अतः सेवा परं चित्तं विधाय स्थीयतां सुखम् चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति तथैव तस्य लीलेऽपि मत्वा चिन्तां कृतं त्यजेत् तस्मात् सर्वात्मना नित्यं श्रीकृष्णशरणं मम वदद्भिरेव सततं ध्येयमित्येव मे मतिः। इति श्रीमद्वल्लभाचार्य विरचितं नवरत्नं सम्पूर्णम्। अन्तःकरणमद्वाक्यं सावधानतया शृणु कृष्णात् परं नास्ति दैवं वस्तुतो दोषवर्जितं चाण्डाली चेद्राजपत्नी जाता राज्ञा च मानिता कदाचिदपमानेऽपि मूलतः क्षतिर्भवेत् समर्पणादहं पूर्वम् उत्तमस्थिं सदा स्थितः काममाधमता भाव्या पश्चात्तापो यतो भवेत् सत्यसङ्कल्पतो विष्णुः नान्यथा तु करिष्यति आद्यैव कार्या सततं स्वामिद्रोहोऽन्यथा भवेत् सेवकस्य तु धर्मोऽयं स्वामी स्वस्य करिष्यति आज्ञापूर्वं तु या जाता गङ्गासागरसङ्गमे यापि पश्चान्मधुवने न कृतं तद्वयं मया देहदेशपरित्यागः तृतीयो लोकगोचर पश्चात्तापः कथं तत्र सेवकोऽहं न चान्यथा लौकिकप्रभुवत्कृष्णो न द्रष्टव्यः कदाचन सर्वं समर्पितं भक्त्या
स्वस्ति सुखी भव। प्रौढ़ापि दुहिता यद्वत् स्नेहान्न प्रेष्यते वरे, तथा देहेन कर्तव्यम् वरस्तुष्यति नान्यथा। लोकवच्चेत् स्थितिर्मे स्यात् किं स्यादिति विचारय। अशक्ये हरिरेवास्ति मोहम् आगाः कथञ्चन। इति श्रीकृष्णदासस्य वल्लभस्य हितं वच। चित्तं प्रतिकाराकर्ण्य भक्तो निश्चिन्ततां व्रजेत्। इति श्रीवल्लभाचार्य विरचितो अंतःकरण प्रबोध संपूर्णः। विवेकधैर्ये सततं रक्षणीये तथाश्रय। विवेकस्तु हरिः सर्वं निजेच्छाकः करिष्यति। प्रार्थिते वा ततः किं स्यात् स्वाम्यभिप्राय संशयात्। सर्वत्र तस्य सर्वं हि सर्वसामर्थ्यमेव च। अभिमानश्च संत्याज्यः स्वाम्यहीनत्वभावनात्। विशेषतश्चेदाभ्यास्यात् अन्तःकरणगोचर। तदा विशेषगत्यादि भाव्यं भिन्नन्तु देहितात्। आपद्गत्यादिकार्येषु हठस्त्याज्यश्च सर्वथा। अनाग्रहश्च सर्वत्र धर्माधर्माभ्यदर्शनम्। विवेकोऽयं समाख्यातो धैर्यं तु विनिरूप्यते। त्रिदुःखसहनं धैर्यम् आमृते सर्वतः सदा। तत्रवद्देहवद्भाव्यम् जडवद्गोपभार्यवत्। प्रतीकारो यदच्छात सिद्धश्चेन्नाग्रही भवेत्। भार्यादीनां सतान्येषाम् असतश्चाक्रमं सहेत्। स्वयमिन्द्रियकार्याणि कायवान् मनसा त्यजेत्। अशूरेणापि कर्तव्यम् स्वस्या सामर्थ्यभावनात्। अशक्ये हरिरेवास्ति सर्वमाश्रयतो भवेत्। एतत्सहनमत्रोक्तम् आश्रयोतो निरूप्यते। ऐहिके पारलोके च सर्वथा शरणं हरि। दुःखहानौ तथा पापे भये कामाद्यपूरणे। भक्तद्रोहे भक्ष्यभावे भक्तैश्चातिक्रमे कृते। अशक्ये वा सुशक्ये वा सर्वथा शरणं हरि। अहङ्कारकृते चैव पोष्यपोषणरक्षणे। पोष्यातिक्रमणे चैव तथान्ते वास्यतिक्रमे। अलौकिकमनःसिद्धौ सर्वथा शरणं हरि। एवं चित्ते सदा भाव्यं वाचा च परिकीर्तयेत्। अन्यस्य भजनं तत्र स्वतो गमनमेव च। प्रार्थना कार्यमात्रेऽपि तथान्यत्र विदर्शेत्। अविश्वासो न कर्तव्य सर्वथा बाधकस्तु स। ब्रह्मास्त्रशातकौ भाव्यौ प्राप्तं सेवेत निर्ममः। यथा कथञ्चित् कार्याणि कुर्यादुच्चावचान्यपि। किं वा प्रोक्तेन बहुना शरणं भावयेत् हरिम्। एवमाश्रयणं प्रोक्तं सर्वेषां सर्वदाहितम्। कलौ भक्त्यादिमार्गा हि दुस्साध्या इति मे मतिः। इति श्रीमद्वल्लभाचार्य विरचितं वेदधैर्याश्रय निरूपणं संपूर्णम्।